अद्यतन सुभाषितम् नरस्याभरणं रूपं रूपस्याभरणं गुणः गुणस्याभरणं ज्ञानं ज्ञानस्याभरणं क्षमा अन्वयः नरस्य आभरणं रूपम् अस्ति रूपस्य आभरणं गुणः अस्ति गुणस्य आभरणं ज्ञानम् अस्ति ज्ञानस्य आभरणं क्षमा अस्ति अनुवादः ब्यूटि इस् लैक् एन् आर्नमेण्ट् टु द ह्यूमन् बीङ्ग् Great qualities are an ornament to beauty. Knowledge is an ornament to great qualities. Forgiveness is an ornament to knowledge itself.